श्री शनि भार्या एवं शनि स्तोत्र यह पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्व काम फल प्रदं क्रोडम नीलांजन प्रख्यम नीलजीमोत सन्निभं छाया मार्तंड संभूतं नमस्यामि शनैश्चरम्। ओम नमोर्कपुत्राय शनैश्चराय निहारवर्णांजन नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चर कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजा महिषी तुरंगमा। नामानि शनि भार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्व काम फल प्रदं क्रोडम नीलांजन प्रख्यम नीलजीमोत सन्निभं छाया मार्तंड संभूतं नमस्यामि शनैश्चरम्। ओम नमोर्कपुत्राय शनैश्चराय निहारवर्णांजन नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेय कौशिकस्यापि पिप्पलादो महामुनिः शनैश्चर कृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजा महिषी तुरंगमा। नामानि शनि भार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्व काम फल प्रदं क्रोडम नीलांजन प्रख्यम नीलजीमोत सन्निभं छाया मार्तंड संभूतं नमस्यामि शनैश्चरम्। ओम नमोर्कपुत्राय शनैश्चराय निहारवर्णांजन नीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र।
नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः
पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल
स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम् ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय
सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम् मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत्
तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापी अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं
नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः। शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजा महिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः। शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्।
मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलहप्रिया कलही कंटकी चापि अजामहिषी तुरंगमा। नामानि शनिभार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्यभ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मन्त्रं सर्वकामफलप्रदं। क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने। य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव
कंकाली कलह प्रिया कलही कंटकी चापी अजा महिषी तुरंगमा नामानि शनि भार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलह प्रिया कलही कंटकी चापी अजा महिषी तुरंगमा नामानि शनि भार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते। यः पुरा राज्य भ्रष्टाय नलाय प्रददो किल स्वप्ने शौरिः स्वयं मंत्रं सर्वकामफलप्रदं क्रोडं नीलाञ्जनप्रख्यं नीलजीमूतसन्निभं छायामार्तण्डसम्भूतं नमस्यामि शनैश्चरम्। ॐ नमोऽर्कपुत्राय शनैश्चराय निहारवर्णाञ्जननीलकाय स्मृत्वा रहस्यं भुवि मानुषत्वे फलप्रदो मे भव सूर्यपुत्र। नमोऽस्तु प्रेतराजाय कृष्णवर्णाय ते नमः शनैश्चराय क्रूराय सिद्धिबुद्धिप्रदायिने य एभिर्नामभिः स्तौति तस्य तुष्टो भवाम्यहम्। मामकानां भयं तस्य स्वप्नेष्वपि न जायते। गार्गेयकौशिकस्यापि पिप्पलादो महामुनिः शनैश्चरकृता पीडा न भवति कदाचन। क्रोडस्तु पिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः शौरिः शनैश्चरो मन्दः पिप्पलादेन संयुतः। एतानि शनिनामानि प्रातरुत्थाय यः पठेत् तस्य शौरेः कृता पीडा न भवति कदाचन। ध्वजनी धामनी चैव कंकाली कलह प्रिया कलही कंटकी चापी अजा महिषी तुरंगमा नामानि शनि भार्याह्या नित्यं जपति यः पुमान् तस्य दुःखा विनश्यन्ति सुख सौभाग्यं वर्धते।